पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं हरि ओम्। उत्तमं, महान् सन्तोषः। वयम् अग्रे गच्छामः। वयं रघुवंश श्लोकानां विषये पठन्तः स्मः। तत्र अन्वयक्रमः इति शीर्षके भवन्तः कृपया तृतीयपाठं स्वीकुर्वन्तु। अहं शेर् करोमि। अद्य तृतीयपाठः आङ्ग्लपुस्तके 49 पुटसङ्ख्या। द्वितीयसर्गे चित श्लोकान् वयं पठन्तः स्मः। सर्वेषां पठनार्थम् अत्र कालः नास्ति, समयः नास्ति इति कारणात् श्लोकाः चिताः। इदानीं यावत्पर्यन्तं वयं किं दृष्टवन्तः इत्युक्ते अत्र दिलीपः, अनन्तरं महाराजः दिलीपः, अनन्तरं तस्य पत्नी सुदक्षिणा द्वौ अत्र नन्दिन्याः सेवां कुरुतः। कारणं प्रजार्थम्, अपत्यार्थं गुरोः एतत् मार्गदर्शनम् अनुसृत्य कुरुतः। अनन्तरं वयं दृष्टवन्तः अत्र नन्दिनी इति धेनुः कामधेन्वाः पुत्री, तस्याः सेवा करणीया। प्रातःकाले वयं दृष्टवन्तः पूजां करोति सुदक्षिणा। तदनन्तरं वत्सः पीतः पानार्थं समयं ददाति, सः पूर्णतया पीतः भवति। तदनन्तरं तस्य बन्धनं भवति। अनन्तरं धेनुः चरणार्थं वनाय गच्छति। किञ्चित् दूरं एषा आगतवती महिषी सुदक्षिणा। तदनन्तरं सः किं कृतवान् इत्युक्ते इतः परं भवती गृहं गच्छतु, आश्रमं गच्छतु। अन्य सेवकान् अपि सः आश्रमं प्रेषितवान्। सः स्वयं अत्र वनं प्रति नीतवान् इत्युक्ते सा एव नन्दिनी एव गच्छन्ती आसीत्। दिलीपः तस्याः सेवां कुर्वन् सः तस्य पृष्ठतः गच्छन् आसीत्। तस्मिन् समये सः नन्दिन्याः कृते तृणानि, रसयुक्तानि तृणानि दत्तवान्। अनन्तरं तस्य शरीरे कण्डूयनं कृतवान्। अनन्तरं दंशनिवारणं कृतवान्। सा यथा गच्छति तथा सः गतवान्। तादृशं तस्याः सेवां कुर्वन् सः वनं प्रविष्टवान्। कारणं नन्दिनी अपि वनं प्रविष्टवती। अतः एतदेव अत्रत्य सीन्। इदानीं कविः कथं वर्णयति इति पश्यामः। इदानीं दिलीपः नन्दिन्या सह वनं प्रविष्टवान्, वने गच्छन् अस्ति। इदानीं वयं पठामः। मरुत्प्रयुक्ताश्च मरुत्सखावं समर्च्यमारादभिवर्तमानं
अवाकिरन् बाललताः प्रसूनैः आचारलाजैरिव पौरकन्याः। पुनः एकवारं पठामि। मरुत्प्रयुक्ताश्च मरुत्सखाबं तमर्च्यमारादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैरिव पौरकन्याः। प्रथमं पदविभागः करणीयः। पदविभागः इति अर्थः कः? अत्र श्लोके विद्यमान सन्धियुक्तपदानां विच्छेदं कृत्वा स्थापनीयम्। अन्य किमपि कार्यं नास्ति, केवलं सन्धिविच्छेदं कृत्वा एकैकपदं पृथक् पृथक् वयं स्थापयामः। अत्र मरुत्प्रयुक्ताः च मरुत्सखाबं तम् अर्च्यम् आरात् अभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैः इव पौरकन्याः। एतानि पदानि अत्र श्लोके प्रयुक्तानि सन्ति। सन्धिविच्छेदः कृतः। अत्र सन्धिविषये अपि किञ्चित् पश्यामः। अत्र मरुत्प्रयुक्ताश्च अत्र विसर्गसन्धिः अस्ति। अत्र विसर्गस्य स्थाने सकारादेशः, पुनः परे चकारः अस्ति इति कारणात् शुत्वसन्धि। अत्र विसर्गसन्धिः अपि अस्ति, अनन्तरं व्यञ्जनसन्धिः अपि अस्ति। अनन्तरं मरुत्सखाबं तत्र अनुस्वारसन्धिः, परे व्यञ्जनमस्ति इति कारणात् मकारः अनुस्वारः भवति। अनन्तरं तमर्च्य अत्र गुणिताक्षरमेव, अत्र सन्धिः नास्ति। अर्च्यम् आरात् तत्रापि गुणिताक्षरमेव। अभिवर्तमानम् अवाकिरन् बाललताः, अत्र किमपि सन्धिः नास्ति। बाललता प्रसूनैः, अत्र एक सन्धिः अस्ति। बाललता प्रसूनैः, विसर्गात् परे फा अस्ति इति कारणात् उपद्मानीयः। यद्यपि विसर्गः अत्र लिखितः अस्ति, तथापि तस्य उच्चारणं उपद्मानीयः। बाललता प्रसूनैः इति श्रूयते। अनन्तरं प्रसूनैः आचारलाजैः, अत्र प्रसूनैः, अत्र पुनः विसर्गस्य स्थाने रेपादेशः। कारणं विसर्गात् पूर्वम् ऐ अस्ति इति कारणात् तत्र रेपादेशः, एक विसर्गसन्धिः अस्ति। आचारलाजैः, तत्रापि एक रेप आदेशः, कारणं विसर्गात् पूर्वम् ऐ अस्ति। आचैरिव पौरकन्याः। सन्धि विषये वयं किञ्चित् दृष्टवन्तः। अनन्तरम् अत्र पदानां विषये अत्र श्लोकस्य अर्थम् एकवारं पश्यामः। मरुत्प्रयुक्ताश्च, मरुत् इत्युक्ते वायुकारणात्, मरुत्प्रयुक्ताश्च, प्रयुक्तः इत्युक्ते तस्य कारणात्। अनन्तरं बाललताः, बाललताः लताः नूतनलताः इति चिन्तयतु। बाललताः प्रसूनैः, प्रसूनम् इत्युक्ते पुष्पं। लताः भवन्ति चेत् तत्र पुष्पाणि भवन्ति किल। प्रसूनैः अवाकिरन्, अवाकिरन् इत्युक्ते अकिरन्, अकिरन् कृ धातु, दीर्घ कृ धातु, तद् क्षेपणे इति अर्थे, वर्षति इति अर्थे अवाकिरन्। इदानीं किं भवति इत्युक्ते, एषः दिलीपः
इदानीं वने गच्छन् अस्ति, तत्र वनम् इति कारणात् तत्र वायुः भवति एव। यदा वायुः भवति तदा लताः सन्ति, लतानां कम्पनं भवति, कम्पनकारणात् लता मध्ये विद्यमानपुष्पाणि अधः पतन्ति, तद् अत्र दिलीपस्य पादौ पतन्ति अथवा तस्य शिरसि पतन्ति, तस्य उपरि पतन्ति। एकः विषयः। प्रसूनैः अनन्तरं बाललताः अवाकिरन् केन कारणेन? मरुत् कारणेन, वायुकारणेन। इदानीं कस्य कृते? मरुत्सखाबं तं बाललताः अर्चयन्ति पुष्पैः। कल्पना। वायुकारणात् यद्यपि पुष्पाणि अधः पतन्ति, तस्य उपरि पतन्ति, कविः अत्र वदति बाललताः तस्य पूजां कुर्वन्ति इति। कस्य पूजां कुर्वन्ति? तं पूजां कुर्वन्ति। तम् इति एकं पदमस्ति, तं पूजां कुर्वन्ति। तम् इत्युक्ते तत्र अत्र कः? अत्र दिलीपः एव। दिलीपं पूजां कुर्वन्ति। सः दिलीपः कीदृशः? सः दिलीपः अर्च्यं पूज्य योग्यः, अर्च्यं पूजनीयं दिलीपम्। अनन्तरं पुनः सः कीदृशः? मरुत्सखाबम्। मरुत् इत्युक्ते वायुः। मरुत् तस्य स्नेहितः, सखा अग्निः। कारणं यत्र मरुत् अनन्तरम् अग्निद्वयोः मध्ये स्नेहितभावः अस्ति। तेन कारणेन यदा अग्निः अस्ति तदा यदा वायुः प्रवृत्तः भवति तदा अग्निः उच्चैः गच्छति, बहु विस्तृतः भवति यत् सर्वं। मरुत् अनन्तरम् अग्निद्वयोः मध्ये एक स्नेह्यभावम् अस्ति इति कारणात् मरुत्सखः अग्निः। इदानीं सखः मरुत्सखः इति वदामः, किन्तु सखा इति वक्तव्यं। सखा प्रथमाविभक्ति एकवचनं, किन्तु प्रातिपदिकं सखी। सखी ह्रस्व इकारः, कवि शब्दवत् पुल्लिंग प्रातिपदिकं सखी, किन्तु सखी कवि शब्दवत् रूपाणि न स्वीकरोति। अत्र कवि कवयः भवति। अत्र सखी शब्दः सखा सखायै सखायः इति भवति। सखा इति रूपं स्वीकरोति प्रथमाविभक्ति एकवचने, किन्तु यदा समस्तपदं भवति तदा तद् समस्तपदम् अकारान्तः भवति। यथा राजन् नकारान्त प्रातिपदिकं, तद् राजा भवति, आकारान्त रूपं स्वीकरोति। आकारान्त पदं राजा इति भवति। राजन् प्रातिपदिकं नकारान्त एव प्रातिपदिकं, राजा इति भवति। किन्तु यदा समस्तपदं भवति चेत् तदा महाराजः इति भवति, पदम् अकारान्तः भवति, महाराजः इति, युवराजः। तादृशं सखी शब्दः सखा भवति, किन्तु यदा समस्तपदं भवति तदा अकारान्तः भवति, कृष्णसखः, रामसखः इति। तादृशमेव अत्र मरुत्सखः अग्निः। मरुत्सखः अग्निः। अस्तु, अत्र यदपि समस्तपदम्। अनन्तरं एषः अग्निवत् अस्ति, समस्तपदम्। आभा तस्य कान्तिः, कस्य कान्तिः? दिलीपस्य कान्तिः अग्निवत् अस्ति। मरुत्सखा सख आभम्, एतत् सर्वं यदा वयं समस्तपदस्य विग्रहं कुर्मः तदा वयम् अवगच्छामः। अत्र कवि किं वदति इत्युक्ते दिलीपः अग्निवत् कान्तियुक्तः तेजस्वी आरात् इत्युक्ते समीपे
अभिवर्तमानम् अस्ति, समीपे आगच्छन् अस्ति अथवा अस्ति इति अर्थे भवति। वृत् धातु वर्तते, अनन्तरं वर्तते आत्मनेपदी इति कारणात् अत्र वर्तमानं शानच् समीपे अस्ति इति अर्थे। अनन्तरम् इदानीं कः अर्थः? समीपे अग्निसदृशः तेजस्वी दिलीपः आगच्छति, तं बाललताः पुष्पैः तस्य पूजां कुर्वन्ति, पुष्पैः पूजयन्ति, पुष्पाणि तस्य उपरि वर्षन्ति। कारणं ते ताः बाललताः वायुना प्रयुक्ताः। अत्र एक दृष्टान्तं वदति कविः। एतत् कथं दृश्यते इत्युक्ते, यदा महाराजः नगरे बहिः आगच्छति, तस्य प्रसादतः बहिः आगच्छति, तदा अत्र पौरकन्याः, नगर युवत्यः, बालिकाः तस्य एक स्वागतं कुर्वन्ति। कथं कुर्वन्ति इत्युक्ते लाजैः कुर्वन्ति। लाजः इत्युक्ते तमिळ् भाषायां वदामः पोरि, नेर्पोरि। तैः इदानीन्तनकाले वयं किं कुर्मः, यदा कोऽपि प्रधानमन्त्री वा अन्य ज्येष्ठः पूजनीयः स्वामी जनाः आगच्छन्ति चेत् वयं पुष्पैः तेषाम् उपरि एतद् वर्षयन्तः सन्ति जनाः। अनन्तरं तस्य पूजां कुर्वन्ति, पुष्पैः पूजां कुर्वन्ति। किन्तु तस्मिन् काले इदानीमपि अस्ति, लाजः एक शोभा सूचना वस्तु। अतः लाजैः लाजैः पौरकन्याः यथा दिलीपस्य अर्चनं कुर्वन्ति अथवा स्वागतं कुर्वन्ति, तथा अत्र वने बाललतः, तेन कारणेनैव बाललतः। अत्र एतद् सम्प्रदायः। यदा महाराजः बहिः आगच्छति तदा नगर युवत्यः बालकन्याः तस्य अर्चनं कुर्वन्ति लाजैः इति एकः सम्प्रदायः। तदिव अत्र बाललताः लाजैः न, इदानीं पुष्पैः तस्य उपरि सिञ्चनं कृत्वा पुष्पैः वर्षयित्वा तस्य स्वागतं कुर्वन्ति इति कविः वदति। अत्र कथं बाललताः पुष्पैः तस्य अर्चनं कुर्वन्ति, पूजां कुर्वन्ति इत्युक्ते अत्र एक लाजिक् आवश्यकं किल। अतः कविः वदति मरुत्प्रयुक्ताः। अत्र वायुः चलति इति कारणात् पुष्पाणि पतन्ति। कस्य उपरि पतन्ति? मरुत्सखाभम्, अग्नितुल्यः यशस्वी अथवा तेजस्वी तस्य उपरि, अत्र दिलीपस्य उपरि इति अत्र कविः वदति। अत्र किमपि सन्देहः अस्ति वा? अग्रे अग्रे वयं पश्यामः। इदानीं साधारणतया अत्र कविः किं वर्णयति इति अहम् उक्तवान्। अस्तु, अनन्तरम् अत्र अन्वयः दत्तः अस्ति पुस्तके, एकवारम् अहमपि पठामि। मरुप्रयुक्ताः बाललताः आरात्। आरात् इत्युक्ते समीपे इति अत्र अर्थः। आरात् इत्युक्ते समीपे अपि भवति, दूरे अपि भवति, सन्दर्भ अनुसृत्य अत्र अर्थः भवति। अत्र समीपे मरुप्रयुक्ताः बाललताः आरात् अभिवर्तमानं, समीपे अभिवर्तमानं मरुत्सखाभम् अर्च्यं तं दिलीपं पौरकन्याः आचारलाजैः इव प्रसूनैः अवाकिरन्। बाललताः प्रसूनैः तम् अवाकिरन्।
मुख्यविषयः तदेव। अस्तु, इदानीं वयं किं कुर्मः, अत्र पदविभागः कृतः, अनन्तरं पुस्तके दत्तं तात्पर्यम् अहम् एकवारं पठामि। प्रतिपदार्थः अहम् उक्तवान् एव, पुस्तके आङ्ग्लभाषया दत्तमस्ति, भवन्तः पठन्तु। तात्पर्यम् अहं पठामि, भवन्तः शृण्वन्तु। यदा दिलीपः अरण्ये गच्छति स्म, तदा मार्गपार्श्वे लताः तस्य उपरि पुष्पाणि अवकीर्णवत्यः। अवकीर्णम् इत्युक्ते क्रीडातु, तद् सेचनं सिञ्चनं वर्षणम् इति अर्थे भवति, वर्षयति इति अर्थे। अनन्तरं तत्र वायुः कारणं वायुः। यदा दिलीपः नगरात् बहिः गच्छति, तदा पुरस्य बालिकाः, नगरबालिकाः अपि एवमेव साम्प्रदायिकलाजाः अवकिरन्ति स्म। तद् एकः सम्प्रदायः। अयं सम्प्रदायः वने अपि दिलीपस्य राजोपचारः कृतः लताभिः। कविकल्पना। अस्तु, इदानीं पदविश्लेषणं कुर्मः। पदविश्लेषणं पश्यामः चेत् प्रथमं पदं मरुत्प्रयुक्ताः। मरुत्प्रयुक्ताः अत्र कुत्र अन्वेति एतत् पदं? बाललताः तत् पदम् अन्वेति। अतः बाललताः तस्य विशेषणमेव मरुत्प्रयुक्ताः। अतः बाललताः स्त्रीलिङ्गे इति कारणात् मरुत्प्रयुक्ताः अपि स्त्रीलिङ्गे भवति। ये सर्वं विशेषणविशेष्यभावः अस्ति चेत् समानलिङ्ग समानवचनं ये सर्वं वयं जानीमः। अतः मरुत्प्रयुक्ता आकारान्तः स्त्रीलिङ्गः, मरुत्प्रयुक्ता शब्दः प्रथमा विभक्ति बहुवचनं, मरुत्प्रयुक्ताः इति अस्ति इति कारणात् बहुवचनं। च अव्ययम्। अनन्तरं मरुत्सखाबम्। अत्र मरुत्सखः इति भवति। अहं पूर्वम् उक्तवान्, यदा सख पदं सखी एव प्रातिपदिकं, तद् समस्तपदे तस्य प्रयोगः भवति चेत् तद् अकारान्तः भवति। अतः मरुत्सखाब, पुनः मरुत्सखाबं कुत्र अन्वेति? कस्य विशेषणं? तं दिलीपस्य विशेषणम्। अतः तदपि पुल्लिङ्गपदम्। अतः मरुत्सखाब अकारान्तः पुल्लिङ्गः, मरुत्सखाब शब्दः द्वितीया विभक्ति एकवचनं। तद् तम् अस्ति, तद् शब्दस्य तकारान्तः पुल्लिङ्गः तद् शब्दः द्वितीया विभक्ति एकवचनम्। अनन्तरम् अर्च्यम् अस्ति। अर्च्यं कुत्र पुनः अन्वेति? अतः दिलीपमेव। अतः अकारान्तः पुल्लिङ्गः अर्च्य शब्दः द्वितीया विभक्ति एकवचनम्। आरात् वदतु भगिनि। இது அர்த்தியம்க்கு நீங்க ஒரு ஈக்குவலன்ட் வேர்ட் சொன்னீங்க, நான் மிஸ் பண்ணிட்டேன். पूजनीयः इति अर्थे। अस्तु, अर्चने कुर्वन्ति किल, तदेव अर्च्यम्। आराधनयोग्यः। अस्तु महोदय, धन्यवादः। अर्चयति तदेव अर्च्यम्। अस्तु, आरात् अव्ययं समीपे इति अर्थे, आरात्। अनन्तरम् अभिवर्तमानं, पुनः तद् दिलीपम् अन्वेति। अतः अभिवर्तमान शब्दः अकारान्तः पुल्लिङ्गः, अभिवर्तमान शब्दः द्वितीया एकवचनम्।
शानच् कृदन्तपदम् अभी वर्तमान वृत्ति धातोः शानच् रूपं वर्तमान अनन्तरं वर्तमानः वर्तमाना वर्तमानम् इति रूपं स्वीकरोति इति वयं जानीमः। अत्र तु पुल्लिङ्गः कारणम् अत्र दिलीपस्य विषये वदति इति कारणात्। अस्तु, अनन्तरम् अवाकिरन् अत्र कृ इति धातु, कृ न कृ दीर्घ ऋ कृ इति धातु क्षेपणे अर्थे कृ धातु अव एक उपसर्गः अव एक उपसर्ग उपसर्गयुक्त कृ धातुः परस्मैपदी भूतकालः लङ् अकिरत् किरति लट् अकिरत् एकवचने अनन्तरं बहुवचने अकिरन् लङ् रूपम् अव अकिरन् अवाकिरन् सवर्ण दीर्घ संधिः अव अकिरन् अवाकिरन् एतद् बहुवचनं प्रथमपुरुष बहुवचनम्। अनन्तरं बाललताः आकारान्तकः स्त्रीलिङ्गः बाललता शब्दः प्रथमविभक्ति बहुवचनम्। अनन्तरं प्रसूनैः प्रसूनं पुष्पं नपुंसकलिङ्गपदानि अकारान्तः नपुंसकलिङ्गः प्रसूनशब्दः तृतीया बहुवचनम्। अनन्तरम् आचारलाजैः आचारलाज लाजः अत्र पुल्लिङ्गपदम् आचार अकारान्तः पुल्लिङ्गः आचारलाज शब्दः तृतीया बहुवचनम्। अनन्तरम् अव्ययम् इव इव एक अव्ययम् पौरकन्याः आकारान्तः स्त्रीलिङ्गः पौरकन्या शब्दः बहुवचनं प्रथमा विभक्ति बहुवचनम्। अत्र किमपि सन्देहः अस्ति वा? अस्तु, इदानीं समासं पठामः। अत्र मरुत्प्रयुक्ताः मरुता प्रयुक्ताः तृतीया तत्पुरुषः वायुना प्रयुक्ताः मरुता मरुत् इत्युक्ते वायुः मरुता प्रयुक्ताः मरुत्प्रयुक्ताः तृतीया तत्पुरुषः मरुत्सखाबं मरुतः सखा मरुत्सखः मरुत् यदा समस्तपदं भवति तदा अकारान्तः भवति अतः मरुत्सखः मरुतः सखा षष्ठी तत्पुरुषः। अनन्तरम् आबा इत्युक्ते कान्तिः मरुत्सखस्य आबा इव आबा यस्य सखः महोदय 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 मरुता எப்படி महोदय बन्ते तृतीया मरुत् शब्दः तकारान्तः भवति शब्दः भवता भवति किल तादृशं मरुत् शब्दः मरुता तकारान्तः ओके ओके मरुता ओके मरुता धन्यवादः महोदय उत्तमम्। अनन्तरं मरुतः सखा षष्ठी तत्पुरुषः। अनन्तरं तदेव मरुत्सखः जातः कारणम् अत्र यदा सखः शब्दः अत्र समस्तपदे भवति चेत् तद् अकारान्तः भवति मरुत्सखः। मरुत्सखस्य आबा मरुत्सखः कः अग्निः एव मरुत्सखः अग्निसदृश आबा अतः मरुत्सखस्य आबा कान्तिः इव आबा यस्य सः बहुव्रीहि मरुत्सखाबः इति प्राप्तवन्तः। पुनः तत्र मरुत्सखाबम् इति अस्ति श्लोके अतः तद् किं करणीयं मरुत्सखाबः कमा तम् इति द्वितीयविभक्ति एकवचनरूप सूचयितुं वयं तम् इति लिखामः मरुत्सखाबम्। अनन्तरं बाललताः बालाश्च लताश्च बाललताः
एतत् विशेषणपूर्वपदकर्मधारयः अहं कर्मधारय इति लिखितवान् विशेषण का बालाः विशेषणं लतानाम् अतः विशेषणपूर्वपदकर्मधारयः बालाश्च लताश्च बाललताः अनन्तरम् आचारलाजैः अत्र विग्रहवाक्ये आचारस्य लाजाः इति षष्ठी तत्पुरुषः किन्तु एतदपि आचारार्थं लाजाः एतद् आचारार्थं तत्र चतुर्थी ध्वन्यते किन्तु अत्र सूत्रं नास्ति इति कारणात् वयं षष्ठी तत्पुरुषः इति वयं विग्रहवाक्यं लिखामः तावदेव किन्तु अर्थः आचारार्थाः लाजाः इत्येव भवन्ति किन्तु तादृशविग्रहवाक्यं लेखितुं न शक्नुमः इति कारणात् आचारस्य लाजाः आचारलाजाः षष्ठी तत्पुरुषः तदनन्तरम् आचारलाजाः तैः कारणम् अत्र आचारलाजैः इति अस्ति इति कारणात् तृतीया बहुवचनरूपं सूचयितुं कमा कृत्वा तैः आचारलाजैः आचारार्थं लाजाः आचारार्थाः लाजाः इति अस्माकं पुस्तके दत्तमस्ति किन्तु विग्रहवाक्यं तादृशं लेखितुम् अनुमतिः नास्ति इति एव अहं चिन्तयामि कारणम् अत्र ईदृश अर्थे चतुर्थी अतः एव तत्पुरुषः लिखितमस्ति पुस्तके किन्तु तद् चतुर्थी तत्पुरुषः इति न लिखितं चतुर्थी तत्पुरुषः इत्युक्ते ईदृशं विग्रहवाक्यं लेखितुं न शक्नुमः कथञ्चित् ते अधिक कन्फ्यूस् न कुर्मः इति उक्तवन्तः स्यात् किन्तु आचारस्य लाजाः इति विग्रहवाक्यं निश्चयेन शुद्धं किन्तु आचारार्थाः लाजाः इति विग्रहवाक्यं पुस्तके दत्तमस्ति इति कारणात् वयं स्वीकुर्मः अस्तु अनन्तरं पौरकन्याः इति अन्य समस्तपदमस्ति पौराः कन्याः पुरं पुर तस्य तद्धितमेव पौरा सिटी इति अर्थे पौराः कन्याः पौरकन्याः विशेषणपूर्वपदकर्मधारयः अनन्तरम् अत्र अलङ्कारः अस्ति उपमा अलङ्कारः अस्ति उपमा अलङ्कारः अस्ति वयं पश्यामः अत्र पौरकन्याः आचारलाजैः दिलीपम् अर्चयन्ति अथवा आराधयन्ति तादृशम् अत्र बाललताः पुष्पैः तम् अर्चयन्ति अथवा आराधयन्ति अत्र पौरकन्याः उपमानं बाललताः उपमेयम् अनन्तरं लाजाः अत्र उपमानं प्रसूनानि अत्र उपमेयम् अनन्तरम् इव इति शब्दः अस्ति उपमावाचकशब्दः अनन्तरम् अवाकिरन् साधारणधर्मः अत्र वर्षन्ति तद् सिञ्चनं तद् साधारणधर्मः अतः अत्र साधारणधर्मः अस्ति उपमानम् अस्ति उपमेयम् अस्ति उपमावाचकम् अस्ति इति कारणात् पूर्णोपमा अनन्तरम् अत्र वृत्तम् उपजातिः उपजातिवृत्तं कथम् इति पश्यामः चेत् अत्र मरुत् प्रयुक्ता अत्र मा अत्र लघुसंज्ञां प्राप्नोति इति कारणात् अत्र प्रथमपादः उपेन्द्रवज्रा अनन्तरं तमर्च्यमाराधितं तम् तकारः अतः पुनः तद् लघुसंज्ञा आरम्भे लघु अस्ति इति उपेन्द्रवज्रा अनन्तरं
अवाकिरन् तदेव तृतीयपादे प्रथम अक्षरं वर्णः लघु लघु इति कारणात् उपेन्द्रवज्रा प्रसूनैः आचारलाजैः अत्र चतुर्थपादस्य प्रथम अक्षरम् आचार आ गुरु अस्ति इति कारणात् इन्द्रवज्रा अतः उपेन्द्रवज्रा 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 इन्द्रवज्रा मिश्रणमस्ति इति कारणात् उपजातिवृत्तम् एतत् सर्वं किमर्थम् इत्युक्ते इदानीम् अस्माकं परीक्षासमये इन्द्रवज्रा उपेन्द्रवज्रा विषये अस्माकं किमपि कष्टं न भवति अनन्तरम् अन्ये एकवृत्तमस्ति अत्र अनुष्टुप् छन्दः तद् बहु परिचितः भगवद्गीता वयं पठितवन्तः अतः तत्र कष्टं न भवति अनन्तरम् एकमेव अस्ति अनन्तरं वसन्ततिलक इतोपि बृहत् छन्दः भवति चेत् तद् वसन्ततिलक अतः छन्दविषये यत् अस्माकं पद्धतिमध्ये अस्ति तद् वयं सुलभतया उत्तरं दातुं शक्नुमः द्वितीय कोविदस्तरे अत्र किमपि सन्देहः अस्ति वा ஒரு வாட்டி அந்த ஆச்சாரார்த்தாக லாஜாக அது என்ன பண்ணணும் ஆன்சர் षष्ठी तत्पुरुषवा இல்ல चतुर्थी तत्पुरुष பொண்ணுமா न षष्ठी तत्पुरुष षष्ठी तत्पुरुषः ईदृशम् आचारस्य लाजाः इति लिखित्वा षष्ठी तत्पुरुषः लिखतु नो चेत् यदा पुस्तके दत्तम् आचारार्थाः लाजाः लिखित्वा केवलं तत्पुरुषः इति लिखतु यदा पुस्तके दत्तं तथा लिखतु अत्र षष्ठी वा चतुर्थी वा न लिखतु आचारार्थाः लाजाः तत्पुरुषः इति लिखतु नो चेत् यथा मया उक्तम् आचारस्य लाजाः आचारलाजाः षष्ठी तत्पुरुषः इति लिखतु एतदेव अर्थः आचारार्थाः लाजाः एव अतः तद् अस्माकं ज्ञानार्थं सूचितवन्तः अनन्तरं तत् एकं तत्पुरुषः इति लिखितवन्तः अतः तत्पुरुषः इति लिखतु स्पष्टं थैंक यू सर धन्यवादः अन्ये किमपि सन्देहः अस्ति वा नो चेत् वयं किं कुर्मः इदानीम् अग्रे गच्छामः अग्रिमश्लोकं स्वीकुर्मः पञ्चमः श्लोकः अस्माकं पुस्तके एतो 25 श्लोकः अत्र द्वितीयसर्गे इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य पुनः एकवारं पठामि इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य पदविभागं कुर्मः इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्त यतीयुः त्रिगुणानि तस्य दिनानि दीन उद्धरण उचितस्य दीनोद्धरणोचितस्य समस्तपदं तस्य ईदृशं विग्रहं कुर्मः चेत् समस्तपदे समस्तपूर्णतया भवति एव एतद् अस्माकम् अवगमनार्थम् अहं तद् डैश् कृत्वा दर्शितवान् किन्तु यदा पदच्छेदं कुर्मः चेत् सन्धिविच्छेदं कुर्मः चेत् तद् दीनोद्धरणोचितस्य इति एव लेखनीयम् अस्तु अत्र प्रथमम् एतस्य अर्थम् अवगच्छामः इत्थम् इत्युक्ते ईदृशम् इदानीं वयं पठितवन्तः अत्र सेवा करोति ईदृशं सेवा करोति सः दिलीपः महाराजः
कथं तस्य वनं नयति, अनन्तरं कवलैः तस्य तृणानि आस्वाभिः तृणैः तस्य सेवां करोति, कण्डूयनं करोति, वनं प्रतिदिनं नयति, अनन्तरं मक्षिकानां निवारणं करोति, स्वैरगतैः गन्तुम् अनुमतिं ददाति। अनन्तरं कालिदासः बहु अधिकं वर्णनं करोति, नन्दिन्याः वनस्य विषये सर्वं करोति एव। इदानीं वयं पूर्वश्लोके दृष्टवन्तः, सः इदानीं वने प्रविष्टवान्, ये सर्वं चलति। कति दिनानि? 21 दिनानि गतानि, तादृशं प्रतिदिनं नयति, अनन्तरं सुदक्षिणापूजां करोति, सर्वम् इत्थं व्रतं धारयतः कः व्रतं धृतवान्? दिलीपः। महनीयकीर्तेः सः दिलीपः व्रतं स्वीकृतवान्। किमर्थं? प्रजार्थं। प्रजा इत्युक्ते सामान्य अर्थः लोकः जनाः इति, अत्र प्रजा इत्युक्ते अपत्यम्, अपत्यार्थं सः ईदृशं व्रतं धृतवान्। तस्याः नन्दिन्याः धेनोः सेवां करणीयमिति। तद् सः एकाकी कृतवान् वा? न, महिष्या समं। समम् इत्युक्ते सः, साकं समं सः, सर्वं सः अर्थे भवति। तृतीया विभक्तिं स्वीकरोति, अतः एव महिषी महिष्या, महिष्या सह, समम् इत्युक्ते सः। इदानीं सः आराधनं करोति। कथम् आराधनं करोति? एक व्रतं स्वीकृत्य, व्रतं स्वीकृत्य, इत्थम् ईदृशं व्रतं स्वीकृत्य सः आराधयति। अनन्तरं सप्त त्रिगुणानि, त्रिगुणानि सप्त इत्युक्ते 3 into 7, 21 दिनानि गतानि, व्यतीतानि। अतः दिनानि दत्तमस्ति, तस्य दिनानि गतानि। अनन्तरं दिलीपस्य विषये पदद्वयमस्ति, महनीयकीर्तेः। तस्य महती कीर्तिः अस्ति, तादृशः कीर्तिमान् दिलीपः। अनन्तरं दीनोद्धरण उचितः, दीनानाम् उद्धरणे उचितः। उचितः इत्युक्ते समर्थः इति अर्थः भवति। उचितः बहु अर्थः भवति, उचितः इत्युक्ते समर्थः। दीनानाम् उद्धरणे समर्थः, तादृशचित्तयुक्तः। केवलं चित्तं न, तस्य सामर्थ्यमस्ति। तादृशः, तादृशस्य महाराजस्य दिनानि, अत्र तस्य, तस्य इत्युक्ते दिलीपस्य, तस्य विशेषणमेव महनीयकीर्तेः, अनन्तरं दीनोद्धरणचितस्य, सर्वं तस्य, तस्य षष्ठी तस्य विशेषणानि एव। कीदृशः दिलीपः? दिलीपः महनीयकीर्तियुक्तः, अनन्तरं दीनानाम् उद्धरणे, पुअर् पीपल्, तेषाम् उद्धरणे समर्थः। तादृशस्य महाराजस्य दिनानि गतानि। कति दिनानि गतानि? 21 दिनानि गतानि। कथं गतानि? ईदृशं नन्दिन्याः सेवां कृत्वा गतानि। तद् केन कारणेन सः सेवां कृतवान्? प्रजार्थं सः सेवां कृतवान्। सः एकाकी सेवां कृतवान् वा? न, सः महिष्या सह सेवां कृतवान्। अनन्तरं किं कृत्वा सेवां कृतवान्? एक व्रतम् इति स्वीकृत्य सः सेवां कृतवान्। कालिदासः वर्णयति कीदृशव्रतं सः स्वीकृतवान् इति। सर्वश्लोकम् अत्र न दत्तमस्ति, किन्तु सः किं कृतवान्?
यदा रात्रिसमये अपि सः तत्र एव वासं कृतवान्, यावत् पर्यन्तं सा तिष्ठति नन्दिनी, एषः एव तिष्ठन् आसीत्। यदा सा जलं पिबति तदा एव एषः अपि जलं पीतवान्, यदा सा आहारं स्वीकरोति तदा एव एषः आहारं स्वीकृतवान्, यदा सा अधः विश्रामं करोति उपविशति तदा एव दिलीपः अपि उपविष्टवान्, यदा नन्दिनी निद्रां कृतवती तदा दिलीपः निद्रां कृतवान्, यदा सा उत्थितवती दिलीपः उत्थितवान्। सामान्य सेवा न, एतद् व्रतं स्वीकृत्य सः तादृशं सेवां कृतवान्, अतीव सेवा। तादृशश्लोकाः बहु उत्तमश्लोकाः सन्ति, तत्सर्वं वयं पठितुम् अवकाशः नास्ति इति कारणात् अत्र न योजिताः, किन्तु ईदृशविषयाः पृष्ठभागे सन्ति इति अहं वदन् अस्मि। इदानीम् अत्र अर्थविषये किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयम् अग्रे गच्छामः। अनन्तरं प्रतिपदार्थम् अहम् उक्तवान् एव, अनन्तरं पुस्तके अपि दत्तमस्ति आङ्ग्लभाषया, भवन्तः कृपया पठन्तु। अनन्तरं तात्पर्यं यत् पुस्तके दत्तमस्ति तद् अहं पठामि। तात्पर्यम् एवं चक्रवर्ती दिलीपः पत्न्या सुदक्षिणया सह व्रतं गृहीतवान्, सन्तानप्राप्तिः एव तस्य उद्देशः आसीत्। सः दीनानाम् उद्धारे सदा दत्तचित्तः भवति स्म, तस्य कीर्तिः सर्वत्र प्रसृता आसीत्। प्रतिदिनं सः नन्दिन्याः सेवां करोति स्म। एवं 21 दिनानि गतानि। तदेव तात्पर्यम्। इदानीं वयं अन्वये रचनां कुर्मः आकाङ्क्षापद्धतिद्वारा। आकाङ्क्षापद्धति व्यतीयुः। प्रथमं किं करणीयं? क्रियापदं स्वीकरणीयम्। अत्र व्यतीयुः इति क्रियापदमस्ति, तद् स्वीकुर्मः चेत् गतानि इति अर्थे। व्यतीयुः गतानि। कानि व्यतीयुः? दिनानि व्यतीयुः, दिनानि गतानि। कति दिनानि? 7। केवलं 7 वा? अत्र केवलं कति दिनानि? 7। कीदृशानि 7? त्रिगुणानि 7। इदानीं त्रिगुणानि 7स्य विशेषणम्। अत्र अस्माकं एतद् गणितमध्ये, संस्कृतगणितविषये गुण इत्युक्ते मल्टिप्लिकेशन्, त्रिगुण इत्युक्ते 3 टाइम्स्। गुण तस्य बहु अर्थः अस्ति। अत्र कस्मिन् अर्थे प्रयुक्तः इत्युक्ते त्रिगुणः इत्युक्ते 3 टाइम्स्। 3 गुण 7, 3 टाइम्स् 7 इत्युक्ते 21। अनन्तरं तस्य दिनानि, तस्य दिनानि पुनः कीदृशस्य? तस्य दीनोद्धरणोचितस्य तस्य, पुनः कीदृशस्य? महनीय कीर्तेः। महनीय पुनः तद् अनीयपदं, महनीय श्लाघनीय एतत् कृदन्तं। महनीय कीर्तेः पुनः कीदृशस्य? धारयतः। दृधातु धरति तस्य निच् रूपं धारयति। अतः एतत् पुनः अत्र एक शत्रन्तपदं धारयत्। निच् रूप शत्रु। धारयति, धारयत् शत्रुरूपम्। अतः धारयन् प्रथमाविभक्ति भवति। धारयतः षष्ठी एकवचनरूपं। धारयतः किं धारयतः? व्रतं धारयतः। कया समं धारयतः? महिष्या समं। समम् इत्युक्ते सह, सह अर्थे समम्।
महिष्या सह। यदा समम् इति समं वा भवतु अथवा सह वा भवतु तदा अत्र तृतीया विभक्ति एव भवति। अतः एव महिष्या, महिषी इत्युक्ते राज्ञी, अनन्तरं महिष्या तृतीया रूपं। किमर्थं धारयतः? प्रजार्थम्, अपत्यार्थं, सन्तत्यार्थं, प्रजार्थं। कथं धारयतः? इत्थम्, इत्थम् इति सर्वं यदा पूर्वं वर्णितवान् किल कविः, तादृशम्। अस्तु, इदानीं वयं पासिङ्ग् कुर्मः। पासिङ्ग् इत्युक्ते अत्र किं वदामः? पदविश्लेषणम्। इत्थं न मीनिङ्ग् सर्? इत्थम् इन् दिस् वे, ओके, अव्ययम्। इन् दिस् वे, इत्थम्। विच् वे? पूर्वमेव सर्वम् उक्तवान्। कण्डूयनैः, अनन्तरं सर्वं अन्य आराधनैः, दंशनिवारणैः, अनन्तरं व्रतं वनं प्रति नयनं, सर्वकार्याणि सर्वम् उक्तवान् किल, वयं पठितवन्तः। तादृशं सः तस्य आराधनं कृतवान्, तस्य सेवां कृतवान्। इत्थं व्रतं धारयन् सः सेवां कृतवान्। अस्तु, इत्थम् इत्युक्ते ईदृशम् अर्थे। इत्थम् एक अव्ययम्। व्रत, व्रतम् इति दत्तमस्ति। अकारान्तः नपुंसकलिङ्ग व्रतशब्दः द्वितीयविभक्ति एकवचनम्। अनन्तरं धारयतः शत्रुन्तपदं, धारयत् प्रातिपदिकं। तकारान्तः धारयत् शब्दः पुल्लिङ्गः, षष्ठी एकवचनम्। अनन्तरं प्रजार्थम्, अकारान्तः नपुंसकलिङ्गः प्रजार्थशब्दः द्वितीयविभक्ति एकवचनम्। अर्थ तद् नपुंसकलिङ्गे अपि भवति, पुल्लिङ्गे अपि भवति। अत्र नपुंसकलिङ्गे प्रयुक्तः प्रजार्थशब्दः। अनन्तरम् अव्ययं समं सः इति अर्थे भवति। अनन्तरं महिषी, ईकारान्तः स्त्रीलिङ्गः महिषी शब्दः, तृतीया एकवचनं। महिषी इत्युक्ते तद् मह इति एक धातुः अस्ति, तस्मात् एव महापुरुषः, महति, महान्, महान्तौ, महान्तः सर्वं पदप्राप्तिः भवति। अत्र महिषी अपि मह इति धातुतः। महिषी इत्युक्ते कः अर्थः इत्युक्ते एकः राजा अस्ति, महाराजः अस्ति चेत् तस्य बह्व्यः पत्न्यः भवन्ति। तासु एका एव महिषी भवति, सा क्वीन् इति वदामः। यदा पट्टाभिषेकः भवति तदा राजा अस्ति, महाराजस्य समीपे सा एव उपविशति, अन्ये पत्न्यः न उपविशन्ति। सामान्यतया ज्येष्ठा भवति, किन्तु तदपि अत्र महाराजस्य इच्छा। अतः महिषी इत्युक्ते क्वीन् इति अर्थे प्रयुक्तः भवति। अतः कविः महिषी इति पदप्रयोगं करोति। पश्यतु, पत्नी इति पदप्रयोगं करोति, महिषी इति पदप्रयोगं करोति, अनन्तरं जाया इति पदप्रयोगं करोति। सन्दर्भम् अनुसृत्य यथा सः वर्णयितुम् इच्छति तद् युक्तपदानि अत्र सः आनयति। अतः ईकारान्त स्त्रीलिङ्ग महिषी शब्दः तृतीया एकवचनम्। अनन्तरं महनीयकीर्तिः, महनीयकीर्तिः तदपि पुनः अत्र दिलीपं प्रति गच्छति इति कारणात् पुल्लिङ्ग। यद्यपि कीर्तिः स्त्रीलिङ्गपदं, एतद् समस्तपदं, समस्तपदं भवति चेत् समस्तपदस्य अन्तः विशेष्यमनुसृत्य बहुव्रीहि
अतः बहुव्रीहि सर्वदा विशेषणं भवति, अतः विशेषस्य लिङ्गमनुसृत्य तस्य लिङ्गः भवति। यद्यपि कीर्तिः अत्र स्त्रीलिङ्गपदम्, अत्र समस्तपदं पुनः बहुव्रीहि इति कारणात् द्वीपं प्रति अन्वेति इति कारणात् पुल्लिङ्गपदम्। अतः महनीय कीर्ति प्रातिपदिकं पुल्लिङ्गः, षष्ठी एकवचनं, सप्त सप्त प्रातिपदिकं सप्तन्, सप्तन् प्रातिपदिकं, नित्य बहुवचनं सप्तन्। नकारान्तः नपुंसकलिङ्गः, सप्तन् शब्दः बहुवचनं, प्रथमाविभक्ति बहुवचनं। किन्तु सप्तन् शब्दः त्रिषु लिङ्गेषु भवति। तदेव सप्त बालकाः क्रीडन्ति, सप्त बालिकाः क्रीडन्ति, सप्त मित्राणि गच्छन्ति, सप्त त्रिषु लिङ्गेषु समानरूपं स्वीकरोति। किन्तु अत्र सप्त नपुंसकलिङ्गे तस्य प्रयोगकारणं सप्त अपि एक विशेषणं। कस्य विशेषणं? दिनानि इति पदस्य विशेषणं। दिनं नपुंसकलिङ्गपदम्। अतः सर्वदा विशेषणं विशेष्यस्य लिङ्गम् अनुसृत्य एव भवति। अतः अत्र दिनानि तस्य विशेषणम् इति कारणात् अत्र सप्त नपुंसकलिङ्गे इति एव वक्तव्यं। स्पष्टं? दिनानि नपुंसकलिङ्गे अस्ति इति कारणात्। अग्रे किम् अस्ति? सप्त व्यतीयुः। व्यतीयुः वि, अत्र वि इति एक उपसर्गः अस्ति, अति इति एक उपसर्गः अस्ति, इ इति एक धातु, तस्य लिट्। व्यतीयुः लिट् बहुवचनं, प्रथमपुरुषस्य बहुवचनरूपं व्यतीयुः। वि इति एक उपसर्गः, अतः उपसर्गद्वयम् अस्ति अत्र। वि इति एक उपसर्गः, अति इति एक उपसर्गः, धातुः तु इण् धातु, इण् धातु, इ इति वयं वदामः। भूतकाल, लिट् इत्युक्ते भूतकाल, परोक्षभूतकालः लिट्। प्रथमपुरुष बहुवचनं, प्रथमपुरुष बहुवचनं। अनन्तरं त्रिगुणानि। गुणानि अकारान्तः नपुंसकलिङ्गः, प्रथमा विभक्ति बहुवचनं त्रिगुणानि। तस्य तद् शब्दः दकारान्तः, तद् शब्दः पुल्लिङ्गः, षष्ठी एकवचनं। अनन्तरं दिनानि अकारान्तः नपुंसकलिङ्ग, दिनशब्दः प्रथमा विभक्ति बहुवचनं। अनन्तरं दीनोद्धरण उचितस्य, उचितः उचित, दीनोद्धरणोचित शब्दस्य पुल्लिङ्गशब्दस्य षष्ठी एकवचनम् इति पदविश्लेषण। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयं समस्तपदं प्रति गच्छामः। नैन्थ पुरील सर, वि अदि उपसर्ग व्यतीयुः, वि अति व्यतीयुः इति पदं, क्रियापदं, क्रियापदं। तद् लकारः लिट् लकारः, लिट् इत्युक्ते भूतकालार्थे भवति। लिट् लकारः अर्थः गतानि इति अर्थे भवति। धातुः इण् धातुः, इण् धातुः डिफरेंट डिफरेंट वदनाल तेरला इरुक्कु। बहु बहवः सन्ति किल, कति धातवः सन्ति। अतः इण् धातुः, वि इति एक उपसर्गः, अति इति एक उपसर्गः, अनन्तरम् अण् धातुः, तस्य लिट् रूपं, तदपि बहुवचने प्रथमपुरुष बहुवचनरूपं व्यतीयुः। यावत् जानाति चेत् पर्याप्तम्।
इन् धातोः प्रथमं वयं लिट् न पठितवन्तः। अत्र काव्येषु तु लङ् प्रयोगः भवति वा? यावत्पर्यं न दृष्टवान् एव लङ्। सुभाषितेषु भवति, किन्तु महाकाव्येषु लङ् अस्ति वा न जाने। किन्तु सामान्यतया ते लुङ् अनन्तरं लिट् प्रयोगमेव कुर्वन्ति। अस्तु, अनन्तरं धन्यवादः महोदय। उत्तमम् उत्तमम्। समासं प्रति गच्छामः वा? अन्य किमपि अत्र पदविषये वा अथवा अन्तविषये वा किमपि सन्देहः चेत् पृच्छतु। अस्तु, अस्माकं पुस्तके अपि ईदृशविषयः अत्र अस्ति, अत्र भवन्तः पठितुमपि शक्नुवन्ति। इदानीं समासः प्रजार्थम् अपि समासः। अत्र प्रजायै इदम्, अत्र चतुर्थी तत्पुरुष कारणं सूत्रमस्ति, अतः प्रजायै इदम् इति विग्रहवाक्यं तदेव प्रजार्थं चतुर्थी तत्पुरुषः। महनीयकीर्तेः, महनीया कीर्तिः, केन कारणेन महनीया कीर्तिः? कीर्तिः स्त्रीलिङ्गपदम्, इक्तिन्, अतः कीर्तिः, महनीया कीर्तिः। महनीया स्त्रीलिङ्ग, कीर्तिः स्त्रीलिङ्ग। किन्तु इदानीं कुत्र अन्वेति? अत्र दिलीपम् अन्वेति, दिलीपगतो पुरुषः किल, अतः अत्र यस्य सः इति बहुव्रीहि मध्ये वयं लिखामः। एतत् सर्वं पद्धति। महनीया कीर्तिः यस्य सः, महनीयकीर्तिः। इदानीं महनीयकीर्तिः यदि स्त्रीलिङ्गपदं न पुल्लिङ्गपदं, तेन कारणेन यस्य सः सर्वं सूचना मिलति अत्र, अतः तद् पुल्लिङ्गपदं। केन कारणेन पुल्लिङ्गपदं? बहुव्रीहि सर्वदा विशेषणं भवति, अतः विशेष्यस्य लिङ्गम् अनुसरति। अत्र विशेष्यं दिलीपः, अतः दिलीपः पुल्लिङ्गे इति कारणात् महनीयकीर्तिः अपि पुल्लिङ्गे भवति। इकारान्त पुल्लिङ्गशब्दः तद् कविशब्दवत् भवति। अनन्तरं षष्ठी एकवचनं रूपं दर्शयितुं वयं कमा कृत्वा तस्य लिखामः। एतत् सर्वं वयं जानीमः एव। अनन्तरम् अन्य एक समस्तपदमस्ति त्रिगुणानि। गुणः पुल्लिङ्गपदम्, अनन्तरं बहुवचनं स्त्री अस्ति किल, त्रयः गुणाः। त्रयः गुणाः, गुणाः इत्युक्ते अत्र अरिथमेटिक् मध्ये आवृत्त्यः इति अर्थे भवति, टैम्स् इति अर्थे भवति। येषां तानि, केन कारणेन अत्र येषां तानि इति वयम् आनीतवन्तः? एतद् कस्य विशेषणं? दिनानि, दिनस्य विशेषणं। दिनं नपुंसकलिङ्गपदम्, अतः एतद् नपुंसकलिङ्गे तस्य विग्रहवाक्यं भवति, येषां तानि इति भवति। यद्यपि त्रयः गुणाः पुल्लिङ्गः, तद् पदम् इदानीं यदा बहुव्रीहिः भवति तदनन्तरं तद् किं भवति? अत्र विशेष्यस्य लिङ्गम् अनुसरति, कारणं बहुव्रीहिः सर्वदा विशेषणं भवति। अत्र विशेष्यं दिनं, दिनानि, त्रिगुणानि दिनानि, दिनानि नपुंसकलिङ्गे इति कारणात् अत्र नपुंसकलिङ्ग सूचयितुं वयम् ईदृशं लिखामः, येषां तानि इति लिखामः। तदा एव वयम् अस्माकं ज्ञानं भवति एतद् नपुंसकलिङ्गं, येषां तानि त्रिगुणानि। अस्तु, अनन्तरं दीनोद्धरणोचितस्य, दीनोद्धरणं सन्धि, दीन उद्धरणं कारणात् दीनोद्धरणं जातं। समस्तपदे सन्धि करणीया एव नित्यं। दीनानाम् उद्धरणं दीनोद्धरणं, षष्ठी तत्पुरुषः। दीनोद्धरणे उचितः, दीनोद्धरणोचितः, सप्तमी तत्पुरुषः। पठने पटुः, तादृशमेव, अतः सप्तमी तत्पुरुषः। दीनोद्धरणे उचितः, दीनोद्धरणोचितः। अनन्तरम् अत्र षष्ठी एकवचनरूपम् आनेतव्यम्। अतः किं कुर्मः? दीनोद्धरणोचितः कमा कृत्वा तस्य, तद् षष्ठीरूपं दर्शयति। अत्र किमपि सन्देहः अस्ति वा? अत्र पुस्तके समासः त्रिगुणानि तस्य न दत्तम्, अनन्तरं प्रजार्थं तदपि न दत्तं,
केवलम् अत्र महनीयकीर्तिः अनन्तरं दीनानां तदेव अत्र उट्टङ्कितम् अस्ति पुस्तके। किमर्थं द्वयं त्यक्तवन्तः न जाने, किन्तु प्रजार्थमपि अत्र प्रातिपदिकद्वयम् अस्ति, अतः तदपि समस्तपदम्। अनन्तरं त्रिगुणानि तदपि समस्तपदम्। अत्र आरम्भे 3 अस्ति इति कारणात् एतत् सर्वं द्विगु इति न चिन्तयतु। द्विगु समासः भवति चेत् तत्र आरम्भे संख्या भवति, किन्तु यत्र यत्र आरम्भे संख्या अस्ति सर्वं द्विगुः इति न भवति। अत्र बहुव्रीः। तदपि वयं तस्मिन् समये पठितवन्तः समाससमये। अस्तु, अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु। पुनः अत्र किमपि विशेष अलङ्कारः नास्ति, केवलम् एकः अनुप्रासः अस्ति। अनुप्रासः तु सर्वदा भवति एव। अत्र महिष्या महनीयकीर्त्या महामः अस्ति। अनन्तरं दिनानि दीनोद्धरण दकारः, अत्र अनुप्रासः अस्ति। अनन्तरं छन्दः उपजाति। उपजाति इत्युक्ते अत्र मिश्रणं कथम् इत्युक्ते इत्थं प्रथमपादे प्रथम अक्षरम् इत्थं तद् ह्रस्व, किन्तु परे संयुक्ताक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति, अतः गुरु। अनन्तरं अत्र पश्यामः वा, प्रजा समम्, अत्र स लघुसंज्ञां प्राप्नोति, अतः उपेन्द्रवज्र। प्रथमपादः इन्द्रवज्र, द्वितीयपादः उपेन्द्रवज्र, सप्त सप्त पुनः अत्र सकारात् परे संयुक्ताक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति, अतः इन्द्रवज्र। अनन्तरं दिनानि गतानि, दि लघु, ह्रस्व इति कारणात् लघु, लघु इति कारणात् तद् उपेन्द्रवज्र। अतः अत्र पश्यामः चेत् इन्द्रवज्र, उपेन्द्रवज्र, इन्द्रवज्र, उपेन्द्रवज्र इति मिश्रणम्, अतः उपजातिवृत्तम्। अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयं समापयामः शान्तिमन्त्रेण। सन्देहः अस्ति वा? पुनः पुनः पठनीयं। श्लोकः एतद् भगवद्गीता इव नास्ति, कालिदासः वर्णयति महाकाव्यम्। अनन्तरं विषयः तु सामान्यविषयः न, अनन्तरं कविः अपि सामान्यः न, भिन्नभिन्नप्रयोगः कीदृश वृत्तम् आनयति सर्वं पश्यतु। सामान्यतया एतद् उपजातिवृत्तं तु सुलभवृत्तमेव नास्ति। कथम् एतद् मिश्रणं करोति, इन्द्रवज्र उपेन्द्रवज्र सर्वं मिश्रणं कृत्वा पश्यतु कीदृश एक पिक्चरैस् कथम् अस्माकं पुरतः आनयति सर्वम्। अतः अर्थबोधकं बहु अधिकमस्ति। अस्तु, अग्रे किमपि सन्देहः नास्ति चेत् वयं शान्तिमन्त्रेण समापयामः। अहं शान्तिमन्त्रं वदामः। वदतु भगिनि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। श्री गुरुभ्यो नमः।